ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चषष्टितमे पाठे वयं सर्वादौ तावत् शुद्धौ इति धातोः शुन्धति शुशुन्ध इत्यादीनि रूपाणि साधितवन्तः। अत्र नाम आशीर्लिङ्गलकारे नलोपः भवति इति उक्तम्। अतः शुद्ध्यात् शुद्ध्यास्तां शुद्ध्यासुः इत्यादीनि रूपाणि भवन्ति इति तत्र उक्तं। तदनन्तरं तत्र कवर्गीयान्ताः अनुदात्तेतः इतः अग्रे द्विचत्वारिंशत् धातवः पठिष्यन्ते इत्युक्तं। तत्र तेषु धातुषु अस्माभिः शीकृसेचने, लोकृदर्शने, श्लोकृसङ्घाते, ध्रेकृ शब्दोत्साहयोः, रेकृशङ्कायां, सेकृगतौ इति एते धातवः पठिताः। नाम एतेषां धातूनां सर्वेषामपि रूपाणि अस्माभिः तत्र उक्तानि। तदनन्तरं इदानीं सेकृ इति धातोः अनन्तरं तत्र स्रकि इत्यपि कश्चन धातुः वर्तते। सः धातुः अस्माभिः अधुना पठनीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः याः पठिताः ताः इत्थम् आसन्। अशोपदेशत्वादिति सेकृधातोः परिदासान्नशोपदेशत्वं, द्वितीयतृतीययोस्तु दन्त्याच् परकसादित्वाभावान्नशोपदेशत्वं, ततश्च सकारस्यादेशसकारत्वाभावान्नशत्वम् इति भावः। ये च इघ्रस्वादेशः इत्यभिप्रेत्य आह सिसेक इति इमानि रूपाणि तत्र दृष्टानि। समीचीनम्, अस्तु। अधुना तावत् अस्माकं क्रमे भुहादिप्रकरणस्यास्य षट्षष्टितमः पाठः अग्रे आरब्धः भवति। षट्षष्टितमस्य पाठस्य अस्य आरम्भे तावत् अस्माभिः अग्रिमः धातुः पठनीयः वर्तते। स च धातुः भवति तत्र त्र्यशीतितमः धातुः स्रकि इति। तस्य सः धातुः इदित् वर्तते, अतः इदित्वान् नुम् भवति। व्याख्यातापि तत्र कथयन् अस्ति सस्रङ्के इत्यादौ इदित्वान् नुम् इति। नाम तत्र मूले एतेषां रूपाणि न पठितानि वर्तन्ते, एवं खलु? तत्र उक्तं खलु सेकृ स्रेकृ स्रकि श्रकि श्लघि गतौ त्रयः दन्त्यादयः द्वौ तालव्यादि अशोपदेशत्वान्नशः सिसेके इति एकमेव उदाहरणं दत्तम्। अन्येषां तु रूपाणि स्वयमेव अध्येतृभिः साधयितुं शक्यन्ते इति चिन्तनं ग्रन्थकारस्य प्रायः। अस्तु, तर्हि वयं स्रकि इति धातोः क्षन्तव्यः त्र्यशीतितमः एव धातुः खलु? सत्यं, त्र्यशीतितमः धातुः भवति। आम्, अस्य रूपाणि वदामः। तर्हि इदित्वान्नुं भवति। स्रङ्क इति जायते। स्रङ्कति स्रङ्कतः स्रङ्कन्ति स्रङ्कसि स्रङ्कथः स्रङ्कथः स्रङ्कामि स्रङ्कावः स्रङ्कामः। लिटः एकं रूपं व्याख्यात्रा प्रदत्तं वर्तते सस्रङ्के, एवं खलु? स्रङ्क ए सस्रङ्क ए सस्रङ्के इति रूपं भवति। सस्रङ्के सस्रङ्काते सस्रङ्किरे सस्रङ्किषे सस्रङ्काथे सस्रङ्किध्वे सस्रङ्के सस्रङ्किवहे सस्रङ्किमहे। लुट् स्रङ्किता स्रङ्कितारो स्रङ्कितारः स्रङ्कितासे स्रङ्कितासाथे स्रङ्किताध्वे स्रङ्किताहे स्रङ्कितास्वहे स्रङ्कितास्महे।
सम्यक्। तदनन्तरं लृट् स्रङ्किष्यते स्रङ्किष्येते स्रङ्किष्यन्ते स्रङ्किष्यसे स्रङ्किष्येथे स्रङ्किष्यध्वे स्रङ्किष्ये स्रङ्किष्यावहे स्रङ्किष्यामहे। सम्यक्। लोट् स्रङ्कतां स्रङ्केतां स्रङ्कन्तां स्रङ्कस्व स्रङ्केतां स्रङ्कध्वं स्रङ्कस्व स्रङ्कै स्रङ्कावहै स्रङ्कामहि। तत्र लङ् अस्रङ्कत अस्रङ्केताम् अस्रङ्कन्त अस्रङ्कथाः अस्रङ्केथाम् अस्रङ्कध्वम् अस्रङ्के अस्रङ्कावहि अस्रङ्कामहि। विधिलिङ् स्रङ्केत स्रङ्केयातां स्रङ्केरन् स्रङ्केथाः स्रङ्केयाथां स्रङ्केध्वं स्रङ्के स्रङ्केय स्रङ्केवहि स्रङ्केमहि। आशीर्लिङ्गि स्रङ्किशीष्ट स्रङ्किशीयास्तां स्रङ्किशीरन् स्रङ्किशीष्ठाः स्रङ्किशीयास्थां स्रङ्किशीध्वं स्रङ्किशीय स्रङ्किशीवहि स्रङ्किशीमहि। विधिलिङ् अस्रङ्किष्ट अस्रङ्किषाताम् अस्रङ्किषत अस्रङ्किष्ठाः अस्रङ्किषाथाम् अस्रङ्किध्वम् अस्रङ्किषि अस्रङ्किष्वहि अस्रङ्किष्महि। लृङ् अस्रङ्किष्यत अस्रङ्किष्येताम् अस्रङ्किष्यन्त अस्रङ्किष्यथाः अस्रङ्किष्येथाम् अस्रङ्किष्यध्वम् अस्रङ्किष्ये अस्रङ्किष्यावहि अस्रङ्किष्यामहि। सम्यक्। अग्रे कथयति शकीति व्याख्याता कथयति। मूले तु शकी इति अग्रे नाम स्रकि एतदनन्तरं श्रकि इति दृश्यते खलु। तदनन्तरं श्लकि अस्ति। शकी तु षडशीतितमः धातुः वर्तते। आदौ अस्माभिः चतुरशीतितमः धातुः यः दत्तः चतुरशीतितमः धातुः एवं खलु। तत्सम्बन्धीनि रूपाणि साधनीयानि वर्तन्ते। सम्यक्। अस्तु तर्हि श्रकि अयमपि गत्यर्थकः एव इति त्वान्नं भविष्यति एवं खलु। शङ्कति शङ्कतः शङ्कन्ति शङ्कसि शङ्कतः शङ्कतः शङ्कामि शङ्कावः शङ्कामः। लिट् शस् एवं मया तु दोषः आचर्यमाणः वर्तते। आत्मनेपदी खलु अयं धातुः। एवमेव गतधातोः लट्लकारः अपि यदि मया स्रङ्कति स्रङ्कतः स्रङ्कन्ति इत्युक्तं तर्हि सः परिष्करणीयः क्षन्तव्यः। स्रङ्कते स्रङ्केते स्रङ्कन्ते स्रङ्कसे स्रङ्केथे स्रङ्कद्वे स्रङ्के स्रङ्कावहे स्रङ्कामहे। अस्तु इदानीं शकी इत्यस्य वदामः। शङ्कते शङ्केते शङ्कन्ते शङ्कसे शङ्केथे शङ्कद्वे शङ्के शङ्कावहे शङ्कामहे। समीचीनं। ततः तत्र आम् लिट् षट्शङ्के षट्शङ्काते षट्शङ्किरे षट्शङ्किषे षट्शङ्काथे षट्शङ्किद्वे षट्शङ्के षट्शङ्किवहे षट्शङ्किमहे। लोट् शङ्किता शङ्कितारौ शङ्कितारः शङ्कितासि शङ्कितासे शङ्कितासाथे शङ्किताध्वे शङ्किताहे शङ्कितास्वहे शङ्कितास्महे। लृट् शङ्किष्यते शङ्किष्येते शङ्किष्यन्ते शङ्किष्यसे शङ्किष्येथे शङ्किष्यध्वे शङ्किष्ये शङ्किष्यावहे शङ्किष्यामहे। तदनन्तरं लोट् शङ्कतां शङ्केतां शङ्कन्तां शङ्कस्व शङ्केथां शङ्कध्वं शङ्कै शङ्कावहै शङ्कामहै। लङ् अशङ्कत अशङ्केताम् अशङ्कन्त अशङ्कथाः अशङ्केथाम् अशङ्कध्वम् अशङ्के अशङ्कावहि अशङ्कामहि। लिङ् शङ्केत शङ्केयातां शङ्केरन् शङ्केथाः शङ्केयाथां शङ्केध्वं शङ्केय शङ्केवहि शङ्केय शङ्केवहि शङ्केमहि। सम्यक्। तदनन्तरं आशीर्लिङ् शङ्कीशीष्ट शङ्कीशीयास्तां शङ्कीशीरन् शङ्कीशीष्ठाः शङ्कीशीयास्थां शङ्कीशीध्वं शङ्कीशीय शङ्कीशीवहि शङ्कीशीमहि। लुङ् अशङ्किष्ट अशङ्किषाताम् अशङ्किषत अशङ्किष्ठाः अशङ्किषाथाम् अशङ्किध्वम् अशङ्किषि अशङ्किष्वहि अशङ्किष्महि। लृङ् अशङ्किष्यत अशङ्किष्येताम् अशङ्किष्यन्त अशङ्किष्यथाः अशङ्किष्येथाम् अशङ्किष्यध्वम् अशङ्किष्ये अशङ्किष्यावहि अशङ्किष्यामहि। समीचीनं। ततः तत्र अग्रिमः धातुः भवति श्लकि। श्लकि गतौ इति कथयति मूले। अयमपि इदित् वर्तते अतः इदित्वा नुं भविष्यति। कथं रूपाणि? श्लङ्कते श्लङ्केते श्लङ्कन्ते श्लङ्कसे श्लङ्केथे श्लङ्कध्वे श्लङ्के श्लङ्कावहे श्लङ्कामहे। सम्यक्। ततः लिटि
शश्लङ्के शश्लङ्काते शश्लङ्किरे शश्लङ्किषे शश्लङ्काथे शश्लङ्किध्वे शश्लङ्के शश्लङ्किवहे शश्लङ्किमहे लोटि नैव लुटि श्लङ्किता श्लङ्कितारो श्लङ्कितारः श्लङ्कितासि श्लङ्कितासे श्लङ्कितासाथे श्लङ्किताध्वे श्लङ्कितास्वहे श्लङ्कितास्महे श्लङ्किताहे श्लङ्कितास्वहे श्लङ्कितास्महे सम्यक् लृट् श्लङ्किष्यते श्लङ्किष्येते श्लङ्किष्यन्ते श्लङ्किष्यसे श्लङ्किष्येथे श्लङ्किष्यध्वे श्लङ्किष्ये श्लङ्किष्यावहे श्लङ्किष्यामहे सम्यक् तदनन्तरं लोट् श्लङ्कतां श्लङ्केतां श्लङ्कन्तां श्लङ्कस्व श्लङ्केथां श्लङ्कध्वं श्लङ्के श्लङ्कै श्लङ्कावहै श्लङ्कामहै लङ् अश्लङ्कता अश्लङ्केताम् अश्लङ्कन्त अश्लङ्कथाः अश्लङ्केथाम् अश्लङ्कध्वम् अश्लङ्के अश्लङ्कावहि अश्लङ्कामहि लिङ् श्लङ्केत श्लङ्केयातां श्लङ्केध्वं श्लङ्केथाः श्लङ्केयाथां श्लङ्के पुनः वदामि श्लङ्केत श्लङ्केयातां श्लङ्केरन् श्लङ्केथाः श्लङ्केयाथां श्लङ्केध्वं श्लङ्केवहि श्लङ्केमहि एवं खलु। ततः अग्रे तत्र अग्रिमः लकारः भवति आशीर्लिङ्लकारः। तत्र श्लङ्कीशीष्ट श्लङ्कीशीयास्तां श्लङ्कीशीरन् ततश्च श्लङ्कीशीष्ठाः श्लङ्कीशीयास्थां श्लङ्कीशीध्वं श्लङ्कीशीय श्लङ्कीशीवहि श्लङ्कीशीमहि सम्यक्। ततः लुङ्लकारः अश्लङ्किष्ट अश्लङ्किषाताम् अश्लङ्किषत अश्लङ्किष्ठाः अश्लङ्किषाथाम् अश्लङ्किध्वम् अश्लङ्कीवहि अश्लङ्किषि अश्लङ्किष्वहि अश्लङ्किष्महि सम्यक्। ततः तत्र अग्रे लृङ्लकारः अश्लङ्किष्यत अश्लङ्किषेताम् अश्लङ्किष्यन्त अश्लङ्किषथाः अश्लङ्किषेथाम् अश्लङ्किष्यध्वम् अश्लङ्किष्ये अश्लङ्किष्यावहि अश्लङ्किष्यामहि सम्यक् इति श्लकि धातोः रूपाणि अपि सिद्धानि। अग्रे तु उक्तमेव मूले यथा उक्तं किं त्रयोदन्त्यादयः तदस्माभिः गते पाठे व्याख्यातम् अथवा अवगतम् अथवा पठितं। द्वौ तालव्यादि इत्यपि पठितम्। अशोपदेशत्वान्नशः सिसेके इति सर्वमपि गतपाठे पठितं वर्तते। रूपाणि अद्य उक्तानि। अस्तु ततः तत्र इदानीम् अग्रे षडशीतितमः धातुः भवति शकिशङ्कायाम् इति व्याख्यातः कथयति। इदित्वान् नुम् इत्याह शङ्कते इति नाम एकं क्रियापदं मूले दत्तं खलु लटः शङ्कते। तर्हि कथं रूपाणि शङ्कते शङ्केते शङ्कन्ते शङ्कसे शङ्केथे शङ्कध्वे शङ्के शङ्कावहे शङ्कामहे। व्याख्यातः अग्रे कथयति शशङ्क इति नाम लिटः रूपम् अन्यत् प्रदत्तं वर्तते खलु तत्र कथयति मूले शशङ्के इति। तर्हि अन्यानि रूपाणि कथं शशङ्के शशङ्काते शशङ्किरे शशङ्किषे शशङ्काथे शशङ्किध्वे शशङ्के शशङ्किवहे शशङ्किमहे सम्यक्। ततश्च लुट् शङ्किता शङ्कितारो शङ्कितारः शङ्कितासे शङ्कितासाथे शङ्किताध्वे शङ्किताहे शङ्कितास्वहे शङ्कितास्महे। ततः लोट् एवं खलु शङ्कतां शङ्केतां शङ्कन्तां शङ्कस्व शङ्केथां शङ्कध्वं शङ्के नैव शङ्कै शङ्कावहै शङ्कामहै। लङ् अशङ्कत अशङ्केताम् अशङ्कन्त अशङ्कथाः अशङ्केथाम् अशङ्कध्वम् अशङ्के अशङ्कावहि अशङ्कामहि। लिङ् शङ्केत शङ्केयातां शङ्केरन् शङ्केथाः शङ्केयाथां शङ्केध्वं शङ्केय शङ्केवहि शङ्केमहि। आशीर्लिङ् शङ्किशीष्ट शङ्किशीयास्तां शङ्किशीरन् शङ्किशीष्ठाः शङ्किशीयास्थां शङ्किशीध्वं शङ्किशीय शङ्किशीवहि शङ्किशीमहि। लुङ् अशङ्किष्ट अशङ्किषाताम् अशङ्किषत अशङ्किष्ठाः अशङ्किषाथाम् अशङ्किध्वम् अशङ्किषि अशङ्किष्वहि अशङ्किष्महि सम्यक्। ततः तत्र अग्रे लृङ्
अशङ्किष्यत अशङ्किष्यत अशङ्किष्येताम् अशङ्किष्यन्त अशङ्किष्यथाः अशङ्किष्येथाम् अशङ्किष्यध्वम् अशङ्किष्ये अशङ्किष्यावहि अशङ्किष्यामहि इत्येवम् इमानि रूपाणि अत्र भवन्ति। सम्यक्। अग्रे तत्र उच्यते अकीति एवं खलु। अकीति नाम अग्रिमः धातुः इत्यर्थः। मूले पश्यामः कस्मिन् अर्थे अकिलक्षणे। सप्ताशीतितमः धातुः भवति अकिलक्षणे। तस्य एकं रूपं दत्तम् अङ्कते। व्याख्याता कथयति लक्षणं चिह्नीकरणम् अङ्कते इति त्वान्नुं। सम्यक्। तर्हि प्रकृते लटि कथं रूपाणि अङ्कते अङ्केते अङ्कन्ते अङ्कसे अङ्केथे अङ्कध्वे अङ्के अङ्कावहे अङ्कामहे। अग्रे कथयति आनङ्के लिटः रूपं कथयति। व्याख्याता कथयति तस्मान्नुड्द्विहलः इति नुट् इति भावः। सम्यक्। पूर्वं पठितं खलु। इदम् अस्माभिः अर्ध इति धातोः सन्दर्भे आनर्द इति रूपम् आनर्द आनन्द इत्यादीनि रूपाणि साधितानि यदा तदा पठितं खलु। अतः प्रकृते नैव तस्मान्नुड्द्विहलः इत्यनेन सूत्रेण नुडागमः भवति। कृताकारात् नाम कृतदीर्घात् अकारात् परतः द्विहल् धातुः यदा भवति तदा तस्य नुडागमः भवति। टित्वात् आद्यवयवः च सः भवति। अतः तत्र अङ्कधातुः भवति अङ्क ए अङ्क अङ्क ए अङ्क ए अत आदेः इत्यनेन दीर्घः आ अङ्क ए। अधुना धातोः नुट् यतोहि दीर्घः आ इति लब्धः अभ्यासे। अतः आ न अङ्के आनङ्के इति रूपं भवति। तर्हि अन्यानि रूपाणि कथम् आनङ्के आनङ्काते आनङ्किरे आनङ्किषे आनङ्काथे आनङ्किध्वे आनङ्के आनङ्किवहे आनङ्किमहे इति लिटि। लुटि अंकिता अंकितारो अंकितारः अंकितासे अंकितासाथे अंकिताध्वे अंकितास्वहे अंकितास्महे अंकिताहे अंकितास्वहे अंकितास्महे। सम्यक्। ततः तत्र अग्रे भवति रूपम् आम् तत्र लृट् भवति खलु लकारः। आम् अतः लृटि तत्र अंकिष्यते अंकिष्येते अंकिष्यन्ते अंकिष्यसे अंकिष्येथे अंकिष्यध्वे अंकिष्ये अंकिष्यावहे अंकिष्यामहे। लोटि अंकताम् अंकेताम् अंकन्ताम् अंकस्व अंकेथाम् अंकध्वम् अंके अंकै अंकावहै अंकामहै। लङि तत्र आडागमः भविष्यति इति विशेषः स्मर्तव्यः। अतः आङ्कत आङ्केताम् आङ्कन्त आङ्कथाः आङ्केथाम् आङ्कध्वम् आङ्के आङ्कावहि आङ्कामहि। सम्यक्। ततः लिङ्लकारे नाम विधिलिङ्लकारे अङ्केत अङ्केयाताम् अङ्केरन् अङ्केथाः अङ्केयाथाम् अङ्केध्वम् अङ्केय अङ्केवहि अङ्केमहि। समीचीनं। ततः अग्रे आशीलिङ्लकारः अङ्कीशीष्ट अङ्कीशीयास्ताम् अङ्कीशीरन् अङ्कीशीष्ठाः अङ्कीशीयास्थाम् अङ्कीशीध्वम् अङ्कीशीय अङ्कीशीवहि अङ्कीशीमहि। सम्यक्। अपि च ततः लुङ्लकारः अङ्किष्ट नैव आडागमः भविष्यति खलु। आङ्किष्ट आङ्किषाताम् आङ्किषत आङ्किष्ठाः आङ्किषाथाम् आङ्किढ्वम् आङ्किषि आङ्किष्वहि आङ्किष्महि। सम्यक्। ततः अग्रे तत्र लृङ्लकारः अत्रापि आडागमः आङ्किष्यत आङ्किष्येताम् आङ्किष्यन्त आङ्किष्यथाः आङ्किष्येथाम् आङ्किष्यध्वम् आङ्किष्ये आङ्किष्यावहि आङ्किष्यामहि। समीचीनं। तदनन्तरं तत्र अग्रे धातुः वर्तते वकि। व्याख्याता कथयति वकि कौटिल्ये इत्यादि स्पष्टं नाम अत्र तु क्लेशः नास्ति इति भावः। समीचीनम्। तर्हि
पश्यामः, पठामः एकवारं। वकी कौटिल्य नाम कौटिल्यार्थे वर्तते। कौटिल्यं नाम वक्रता। अतः तत्र कथं रूपाणि, एकं रूपं मूले प्रदत्तं वर्तते वङ्कते। अन्यानि अपि वदामः, वङ्कते, वङ्केते, वङ्कन्ते, वङ्कसे, वङ्केथे, वङ्कद्वे, वङ्के, वङ्कावहे, वङ्कामहे, लिटि, ववङ्के, ववङ्काते, ववङ्किरे, ववङ्किषे, ववङ्काथे, ववङ्किद्वे, ववङ्के, ववङ्किवहे, ववङ्किमहे। सम्यक्। तदनन्तरं लुटि, एवं खलु। वङ्किता, वङ्कितारो, वङ्कितारः, वङ्कितासे, वङ्कितासाथे, वङ्किताद्वे, वङ्किताहे, वङ्कितास्वहे, वङ्कितास्महे। लृटि वङ्किता, वङ्किष्यते, वङ्किष्येते, वङ्किष्यन्ते, वङ्किष्यसे, वङ्किष्येथे, वङ्किष्यद्वे, वङ्किष्ये, वङ्किष्यावहे, वङ्किष्यामहे। लोटि वङ्कतां, वङ्केतां, वङ्कन्तां, वङ्कस्व, वङ्केथां, वङ्कध्वं, वङ्कै, वङ्कावहै, वङ्कामहै। लङि अवङ्कता, अवङ्केताम्, अवङ्कन्ता, अवङ्केथा, अवङ्कथाः, अवङ्केथाम्, अवङ्कध्वम्, एवं खलु। अवङ्के, अवङ्कावहि, अवङ्कामहि। विधिलिङ्गि वङ्केत, वङ्केयातां, वङ्केरन्, वङ्केथाः, वङ्केयाथां, वङ्केध्वं, वङ्केय, वङ्केवहि, वङ्केमहि। ततः आशीर्लिङ्गि वङ्कीशीष्ट, वङ्कीशीयास्तां, वङ्कीशीरन्, वङ्कीशीष्ठाः, वङ्कीशीयास्थां, वङ्कीशीध्वं, वङ्कीशीय, वङ्कीशीवहि, वङ्कीशीमहि। ततः लुङि अवङ्किष्ट, अवङ्किषाताम्, अवङ्किषत, अवङ्किष्ठाः, अवङ्किषाथाम्, अवङ्किध्वम्, अवङ्किषि, अवङ्किष्वहि, अवङ्किष्महि। सम्यक्। लृङि अवङ्किष्यत, अवङ्किष्येताम्, अवङ्किष्यन्त, अवङ्किष्यथाः, अवङ्किष्येथाम्, अवङ्किष्यध्वम्, अवङ्किष्ये, अवङ्किष्यावहि, अवङ्किष्यामहि। सम्यक्। ततः अग्रे मकि धातुः वर्तते। व्याख्याता अस्मिन् विषये किमपि न वदन् अस्ति, यतोहि स्पष्टमेव वर्तते। सः तु साक्षात् अग्रे कुक् धातोः विषये कथयिष्यति। वयं मकि धातोः विषये अपि पश्यामः। मकि मण्डने इति कथयति, नाम मण्डनं, मण्डनार्थं, खण्डनम् इत्यस्य विपरीतं भवति खलु, मण्डनं। तादृशे अर्थे मकि इति भवति। अतः मङ्कते इति एकं रूपं दत्तं, तस्य रूपाणि वदामः। मङ्कते, मङ्केते, मङ्गन्ते, मङ्कसे, मङ्केथे, मङ्कद्वे, मङ्के, मङ्के, मङ्किवहे, मङ्के, मङ्कावहे, मङ्कामहे, एवं खलु। आम्। ततः लिट् ममङ्के, ममङ्काते, ममङ्किरे, ममङ्किषे, ममङ्काथे, ममङ्किद्वे, ममङ्के, ममङ्किवहे, ममङ्किमहे। तदनन्तरं लुट्, लुट्, लुट् उक्तः नैव, लुट्, लुट् अस्ति। लिटः अनन्तरं लुट्। मङ्किता, मङ्कितारो, मङ्कितारः, मङ्कितासे, मङ्कितासाथे, मङ्किताद्वे, मङ्किताहे, मङ्कितास्वहे, मङ्कितास्महे। लृट् मङ्किष्यते, मङ्किष्येते, मङ्किष्यन्ते, मङ्किष्यसे, मङ्किष्येथे, मङ्किष्यद्वे, मङ्किष्ये, मङ्किष्यावहे, मङ्किष्यामहे। ततः तत्र अग्रे आम्, अग्रे किं भवति नाम लोट् भवति खलु। मङ्कतां, मङ्केतां, मङ्कन्तां, मङ्कस्व, मङ्केथां, मङ्कध्वं, मङ्कै, मङ्कावहै, मङ्कामहै। तदनन्तरं लङ् अमङ्कत, अमङ्केताम्, अमङ्कन्त, अमङ्कथाः, अमङ्केथाम्, अमङ्कध्वम्, अमङ्के, अमङ्कावहि, अमङ्कामहि। विधिलिङ् मङ्केत, मङ्केयातां, मङ्केरन्, मङ्केथाः, मङ्केयाथां, मङ्केध्वं, मङ्कै, मङ्केय, मङ्केय, मङ्केवहि, मङ्केमहि। आशीर्लिङ्गि मङ्किशीष्ट, मङ्किशीयास्तां, मङ्किशीरन्, मङ्किशीष्ठाः, मङ्किशीयास्तां, मङ्किशीध्वं, मङ्किशीय, मङ्किशीवहि, मङ्किशीमहि। सम्यक्। अग्रे लुङ् अमङ्किष्ट, अमङ्किषाताम्, अमङ्किषत, अमङ्किष्ठाः, अमङ्किषाथाम्, अमङ्किध्वम्, अमङ्किषि, अमङ्किष्वहि, अमङ्किष्महि। तदनन्तरं लृङि अमङ्किष्यत, अमङ्किष्येताम्, अमङ्किष्यन्त, अमङ्किष्यथाः, अमङ्किष्येथाम्, अमङ्किष्यध्वम्, अमङ्किष्ये, अमङ्किष्यावहि, अमङ्किष्यामहि। सम्यक्। इति अयं नवाशीतितमः धातुः अपि सम्पन्नः। अधुना 90तमः धातुः अग्रे वर्तते। काकलौल्ये, लौल्यार्थे। लौल्यं नाम किं तत् कथयति। लौल्यं गर्वः चापल्यं च। गर्वः अहङ्कारः,
तस्मिन् अर्थे अपि अयं धातुः भवति। किञ्च चापल्यं, चापल्यार्थे चपलता नाम तद् चञ्चलता विशेषः यः भवति तस्मिन् अर्थे अयं कक इति धातुः प्रयुज्यते। तत्र लटः रूपं प्रददाति, मूले लिटः च ददाति, एकमेकं रूपं चकते चके चकके। वयं तु सर्वाणि रूपाणि पठिष्यामः लटि। ककते ककेते ककन्ते ककसे ककेथे ककद्भे कके ककावहे ककामहे। लिटि चकके चककाते चककिरे चककिषे चककाथे चककिद्भे चकके चककिवहे चककिमहे। सम्यक्। लुटि ककिता ककितारो ककितारः ककितासे ककितासाथे ककिताध्वे ककि ककितास् क्षन्तव्यः। सम्यगेव वदन्नस्मि? आं सम्यगेव सम्यक्। ककितासे ककितासाथे ककिताध्वे उत्तमपुरुषे ककिताहे ककितास्वहे ककितास्महे एवं खलु। लृटि ककिष्यति ककिष्यते ककिष्येते ककिष्यन्ते ककिष्यसे ककिष्येथे ककिष्यद्वे ककिष्ये ककिष्यावहि ककिष्यावहे एत्वं भविष्यति ककिष्यामहे। सम्यक्। तदनन्तरं लोट् एवं किल। लोटः ककतां ककतां ककेतां ककन्तां ककस्व ककेथां ककध्वं ककै ककावहै ककामहै। सम्यक्। तदनन्तरं लङ् भवति। अककत अककयेताम् अककन्त अककथाः अककेथाम् अककध्वम् अकके अककावहि अककामहि। विधिलिङ्गे ककेत ककेयातां ककेरन् ककेः ककेयाथां ककेध्वं ककै ककेय ककेवहि ककेमहि। सम्यक्। आश्रितलिङ्गे ककिशीष्ट ककिशीयास्तां ककिशीरन् ककिशीष्ठाः ककिशीयास्थां ककिशीध्वं ककिशीय ककिशीवहि ककिशीमहि। सम्यक्। तदनन्तरं अग्रे भवति लुङ्लकारः। अककिष्ट अककिषाताम् अककिषत अककिष्ठाः अककिषाथाम् अककिड्ढुम् अककिषि अककिष्वहि अककिष्महि। लृङ्लकारः। अककिष्यत अककिष्येताम् अककिष्यन्त अककिष्यथाः अककिष्येथाम् अककिष्यध्वम् अककिष्ये अककिष्यावहि अककिष्यामहि। सम्यक्। इमानि रूपाणि ककलौल्ये इति धातोः जातानि। इदानीम् एकनवतितमः धातुः अग्रे वर्तते कुकवृक्। द्वानवतितमः च वृक् इति आदाने व्याख्याता कथयति कुकवृके इति कथयति। द्वितीयः ऋदुपदः नाम प्रथमः उदुपदः वर्तते, उकारः उपधायां यस्य वर्तते। द्वितीयः तु ऋदुपदः वर्तते। उभयत्रापि यः अकारः श्रूयमाणः वर्तते तस्य तु अनुनासिकत्वात् इतसंज्ञत्वात् लोपः एव अवगन्तव्यः। किञ्च तत्र अनुनासिकः सः वर्तते। सम्यक्। न तु उदात्तः न तु अनुदात्तः अनुदात्तेत्वा। सम्यक्। नैव अनुदात्तेत् अस्ति खलु। सत्यं सत्यं सत्यम्। अनुनासिकोऽपि वर्तते अनुदात्तेत् अपि वर्तते। अतः एव अनुदात्तेत्वात् अनुदात्तं किदात्मनेपदम् इत्यनेन आत्मनेपदं भवति इति पूर्वं पठितं खलु। अतः सम्यक्। आं तर्हि अग्रे उच्यते द्वितीयः ऋदुपदः। सम्यक्। अग्रे कथयति शपि लघुपदगुणं मत्वा आह कोकते इति। मूले पश्यन्तु। कुकवृक आदाने। आदानं नाम स्वीकारः। दानम् इत्यस्य विपरीतं। कोकते इत्यस्ति। तर्हि कथं नाम तत्र पुगन्तलघुपदस्य चेत्यनेन लघुपदगुणः भवति। उकारस्य स्थाने ओकारः आगच्छति इति भावः। अतः कोकते कोकेते कोकन्ते कोकसे कोकेथे कोकद्भे कोकये कोकावहे कोकामहे। लिटि कथयति चुकुके इति मूले कथयति खलु। मूले लिटः रूपम् आं दत्तमस्ति खलु चुकुके इति। तत्र कथयति असंयोगाल् इति कित्वात् न लघुपदगुणः इति। नाम लघुपदगुणः असंयोगाल् इत्यनेन निषिध्यते इति भावः। अतः चुकुके इत्येव भवति। कथयति अभ्यासस्य च्युत्वम् एवं खलु कुहोश्चुः इत्यनेन कथयति लघुपदगुणे रपरत्वं मत्वा आह। नाम एतत्तु अग्रिमधातोः विषये। एतावता कुकधातोः लिटिरूपाणि कथयामः। चुकुके चुकुकाते चुकुकिरे चुकुकिषे चुकुकाथे चुकुकिद्भे चुकुके चुकुकिवहे चुकुकिमहे एवं खलु। लोटि कोकिता एवं खलु। तत्रापि गुणः सम्भवत्येव खलु।
कोकिता कोकितारो कोकितारः। तत्र मध्यमपुरुषे कोकितासे कोकितासाथे कोकिताध्वे कोकितास्वहे नैव कोकिताहे कोकितास्वहे कोकितास्महे एवं रीत्या रूपाणि भवन्ति। लृटि कोकिष्यते कोकिष्येते कोकिष्यन्ते कोकिष्यसे कोकिष्येथे कोकिष्यध्वे कोकिष्ये कोकिष्यावहे कोकिष्यामहे। सम्यक्। तदनन्तरं लोट् कोकतां कोकेतां कोकन्तां कोकथाः कोकस्व कोकेथां कोकध्वं कोकै कोकावहै कोकामहै। सम्यक्। तदनन्तरं तत्र अग्रिमः लकारः भवति लृट् लकारः। कोकिष्यते कोकिष्येते कोकिष्यन्ते कोकिष्यसे कोकिष्येथे कोकिष्यध्वे कोकिष्ये कोकिष्यावहे कोकिष्यामहे। तदनन्तरं लिट् लकारानन्तरं लोट् लकारः खलु। नैव लोट् लकारोपि उक्तः लङ् लकारः अस्ति खलु लोट् लकारानन्तरम्। आं तत्र कथं रूपाणि अकोकत लघुपदगुणः तत्रापि सम्यक् अकोकत अकोकेताम् अकोकन्त अकोकथाः अकोकेथाम् अकोकध्वम् अकोके अकोकावहि अकोकामहि। तदनन्तरं विधिलिङ्गलकारः कोकेत कोकेयातां कोकेरन् कोकेथाः कोकेयाथां कोकेध्वम् कोकेय कोकेवहि कोकेमहि। सम्यक्। तदनन्तरम् आशीर्लिङ्गलकारः कोकिशिष्ट कोकिशीयास्तां कोकिशीरन् कोकिशिष्ठाः कोकिशीयास्थां कोकिशीध्वं कोकिशीय कोकिशीवहि कोकिशीमहि। तदनन्तरं लुङ्लकारः अकोकिष्ट अकोकिशेता अकोकिष्ट अकोकिश अकोकिष्ट अकोकिषाताम् अकोकिषत अकोकिष्ठाः अकोकिषाथाम् अकोकिड्ढुम् अकोकिषि अकोकिष्वहि अकोकिष्महि। सम्यक्। लृङ्लकारः अकोकिष्ट अकोकिषाताम् अकोकिषत् क्षन्तव्यः पुनः वदामि लृङ्लकारे अकोकिष्यत अकोकिष्येताम् अकोकिष्यन्त अकोकिष्यतः अकोकिष्येथाम् अकोकिष्यध्वम् अकोकिष्यथ अकोकिष्ये अकोकिष्यावहि अकोकिष्यामहि इति कुक् धातोः रूपाणि अत्र पठितानि। सम्यक्। इतः अग्रे अग्रिमः धातुः भवति तं पठामः। तत्र धातुः भवति एवं वृक् वृक् इति नाम द्विनवतितमः धातुः वर्तते खलु वृक्। सोऽयं धातुः अपि तत्र अस्माभिः आदानार्थे एव पठितः खलु। अतः अस्मिन् विषये किं कथयति व्याख्याता पश्यामः। कथयति लघुपदगुणे रपरत्वं मत्वा आह एवं खलु। तत्र वृकधातोः विषये उच्यते। वृकधातोः अपि लिट् विषये उच्यते लिटः विषये उच्यते। ततः पूर्वं तत्र वर्कते इति रूपं दत्तं वर्तते खलु। नैव आमां वर्कते इत्यत्रापि लघुपदगुणः भवति। अतः तत्रैव कथयन्नस्ति। कथयति लघुपदगुणे रपरत्वं मत्वा आह वर्कते एवं खलु। वृक् वृक् शब्दः सार्वधातुकार्धधातुकयोः वर्क् रपरसञ्चसः प्रवर्तते। वर्क् वर्कते वर्केते वर्कन्ते वर्कसे वर्केथे वर्कद्वे वर्के वर्कावहे वर्कामहे। लिटि तु गुणः न भवति। अतः कथयति लिटि असंयोगात् इति कृत्वा न गुणः इति मत्वा आह ववृके इति कथयति। ऊर्ध्वत्वं हलादिशेषः। सम्यक्। आं तर्हि कथं प्रक्रिया वृक् ए अर्थात् वृक् लिट् वृक् ए वृक् लिटः स्थाने तादेशः वृक् ता वृक् ए। सम्यक्। धातोः द्वित्वं वृक् वृक् ए हलादिशेषः व वृक् नैव वृक् ए। अधुना ऊर्ध्वत्वम् अभ्यासस्यात् स्यात् प्रत्यये परतः नाम प्रत्यये परतः अभ्यासस्य अत् इति भवति। अतः स च रपरसन् प्रवर्तते। अतः वर् वृक् ए हलादिशेषः पुनः व वृक् ए इति लभ्यते। सम्यक्। ततः कथयति
रूपाणि साधनीयानि कथं वक्तव्यानि कथं ववृके ववृकाते ववृकिरे मध्यमपुरुषे ववृकिषे वव्रकाथे ववृकिध्वे ववृके ववृकिवहे ववृकिमहे एवं खलु। ततः प्रकृते एवम् इमानि एव खलु रूपाणि ववृकिवहे ववृकिमहे समीचीनम्। आम् अग्रे कः लकारः लुट् लकारः तत्र कथं रूपाणि गुणः भविष्यति वर्किता वर्कितारो वर्कितारः वर्कितासि वर्कितासे वर्कितासाथे वर्किताध्वे वर्किताहे वर्कितास्वहे वर्कितास्महे लृटि वर्किष्यते वर्किष्येते वर्किष्यन्ते वर्किष्यसे वर्किष्येथे वर्किष्यध्वे वर्किष्ये वर्किष्यावहे वर्किष्यामहे सम्यक्। तदनन्तरं तत्र लृट् लकारः अत्र नैव लोट् लकारः तत्र नाम वर्कताम् अत्रापि गुणः तु अत्रापि भविष्यति एव खलु। वर्कतां वर्केतां वर्कन्तां वर्कस्व वर्केतां वर्कध्वम् आदानार्थे अस्ति खलु अयमपि धातुः अतः अस्तु। ततः वर्कै वर्कावहै वर्कामहै सम्यक्। इदानीं लङ् अवर्कता अवर्केताम् अवर्कन्त अवर्कथाः अवर्केथाम् अवर्कध्वम् अवर्के अवर्कावहि अवर्कामहि। विधिलिङ् वर्केता वर्केयातां वर्केरन् वर्केथाः वर्केयाथां वर्केध्वं वर्केय वर्केवहि वर्केमहि। आशीलिङ् वर्किशीष्ट वर्किशीयास्तां वर्किशीरन् वर्किशीष्ठाः वर्किशीयास्तां वर्किशीध्वं वर्किशीय वर्किशीवहि वर्किशीमहि। लुङ् अवर्किष्ठ अवर्किषाताम् अवर्किषत अवर्किष्ठाः अवर्किषाथाम् अवर्किष्ठ्वम् अवर्किषि अवर्किषाथा अवर्किषि अवर्किष्वहि अवर्किष्महि। ततः लुङः अनन्तरं लृङ् अवर्किष्यत अवर्किषेताम् अवर्किष्यन्त अवर्किष्यथाः अवर्किष्येथाम् अवर्किष्यध्वम् अवर्किष्ये अवर्किष्यावहि अवर्किष्यामहि इति भवति। तदनन्तरं तत्र आम् अग्रिमः धातुः द्रष्टव्यः। अग्रे धातुः वर्तते न अत्रैव कश्चन विचारः क्रियमाणः वर्तते। व्याख्याता कथयति ननु कित्वात् परत्वात् गुणः स्यात्। क्वत्यः विषयः अयं लिटि एव उच्यमानं वर्तते। कित्वात् परत्वात् गुणः स्यात् इति उच्यते एवं खलु। तत्र पूर्वमुक्तं खलु लिटि असंयोगात् लिट् इति कित्वान्न गुणः कित्वात् प्रकृते गुणः न भवति नाम कित्वं भवति अस्य। असंयोगात् लिट् इत्यनेन कित्वं क्रियते। असंयोगात् परतः यः लिट् सः किद्वत् भवति इति खलु उच्यते। अतः लिटि गुणः न भवति इत्युच्यते खलु। तत्र उच्यमानं वर्तते ननु कित्वात् परत्वात् गुणः स्यात् नाम असंयोगात् लिट् इत्यपेक्षया पुगन्तलघुपदस्य च इति परत्वं भजते। अतः परत्वात् प्रकृते गुणः स्यात्। कथयति कृते गुणे रपरत्वे संयोगान्तत्वेन कित्वस्य अप्रवृत्त्या अनित्यत्वात् इत्यतः आह सम्यक्। नाम तत्र रपरत्वे नाम रपरत्वं यदि कृतं नाम गुणे रपरत्वे नाम गुणः यदि कृतः रपरत्वमपि जातं यदि तर्हि का स्थितिः जाता। वृक् ए इति खलु स्थितिः। अधुना गुणः भवतु लघुपदगुणः वा आम् लघुपदगुणः। अतः लघुपदगुणः नाम पुगन्तलघुपदस्य चैतन्येन। अतः वर्क् ए इति वृक् ए इति आसीत् खलु वर्क् ए। इदानीं वर्क् ए इति गुणः यदि कृतः तर्हि संयोगः अस्ति। अधुना रेफककारयोः संयोगः अस्ति। संयोगः अस्ति चेत् तर्हि असंयोगात् लिट् कित् इत्यस्य प्रवृत्तिः न स्यात् वा न वा। तदेव कथयति कृते गुणे रपरत्वे
संयोगात् परत्वेन संयोगात् परत्वं कित्वस्य अप्रवृत्त्या अनित्यत्वादित्यत आह नाम अस्य अनित्यत्वं स्यात् कस्य कित्वस्य वा न वा नाम नित्यत्वं न स्यात् परापेक्षयापि नित्यशास्त्रस्य बलीयस्त्वं भवति खलु परन्तु नित्यत्वविचारः अत्र कुतः क्रियमाणः अस्ति इति किञ्चित् इतोपि सूक्ष्मतया चिन्तनस्य अपेक्षा वर्तते पश्यामः आदौ तु अत्र परत्वात् गुणः स्यात् इत्युच्यते खलु परशास्त्रं किं पुगन्तलघुपदस्य च पूर्वशास्त्रं किम् असंयोगाल्लिट् इति खलु तर्हि परत्वात् गुणः स्यात् इत्युच्यते गुणे कथयति कृते गुणे रपरत्वे एवं सम्यक् गुणः क्रियते यदि रपरत्वं भवति तर्हि संयोगात् परतः कित्वं न लभ्यते एवञ्च गुणस्य नित्यत्वमपि न भवति नाम कृते गुणे अकृतेपि गुणे यः प्रवर्तेत नाम कृताकृतप्रसङ्गी यः सः नित्यः इति खलु उच्यते अतः तत्र अनित्यत्वं भवति अस्य कस्य तत्र कित्वस्य अप्रवृत्त्या अनित्यत्वात् नाम असंयोगात् लिट्कित् इत्यस्य अनित्यत्वं भवति अन्यथा परापेक्षयापि नित्यशास्त्रस्य बलीयस्त्वं भवति खलु अतः असंयोगात् लिट्कित् इत्यस्य अनित्यत्वं भवति अनित्यत्वात् प्रकृते पुनः तस्य प्रवृत्तिः न भवति गुणः यदि जातः तर्हि परत्वात् अत्र गुणः प्राप्तः तर्हि गुणः तु अत्र नापेक्षितः तर्हि तदर्थं किं कर्तव्यं तादृशं वचनं किञ्चित् कर्तव्यं येन प्रकृते गुणस्य बाधः कृतः भवतु इति सम्यक् तद् उच्यते वार्तिकमस्ति व्याख्याता तत्र इङ्गितं करोति ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वविप्रतिषेधेन इति मूले पश्यन्तु ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वविप्रतिषेधेन ऋतुपदाः वर्तन्ते ये धातवः तेभ्यः धातुभ्यः विहितः यः लिट् तस्य कित्वम् असंयोगात् लिट् इत्यनेन यत् कित्वं विधेयं तद् गुणात् पूर्वम् अर्थात् पुगन्तलघुपदस्य च इत्यतः गुणः न भवतु गुणात् पूर्वं तत्र कित्वमेव प्रवर्ततां कित्वं यदि प्रवृत्तं तर्हि तु गुणः न भवति असंयोगात् लिट् इत्यस्य उपस्थित्या समीचीनं पूर्वविप्रतिषेधेन इत्युच्यते नाम तुल्यबलविरोधे सति परशास्त्रस्य बलीयस्त्वं भवति इति खलु उच्यते अत्र तु तुल्यबलविरोधे सति पूर्वशास्त्रस्य एव बलीयस्त्वं भवति इति भावः सम्यक् अतः एवं रीत्या अत्र अस्माभिः द्रष्टव्यं सम्यक् ततः नाम लिटः विषये अयं विचारः सः मया अधुना व्याख्यातः अन्यानि च रूपाणि अस्माभिः उक्तान्येव अधुना अग्रिमधातुं प्रविशामः व्याख्याता कथयति चकेति तर्हि मूले अपि किम् अग्रिमः धातुः चक इत्येव वर्तते वा इति चेत् आम् स एव वर्तते 93तमः धातुः चकतृप्तौ प्रतिघाते च इति कथयति व्याख्याता कथयति तृप्तौ अकर्मकः प्रतिघाते तु सकर्मकः भवति अयं धातुः कथयति आम् तर्हि मूले किं रूपं दत्तं चकते इति एकं रूपं दत्तं साधयामः नाम रूपाणि वदामः चकते चकेते चकन्ते चकसे चकेथे चकद्वे एवं खलु चकके चकावहे चकामहे चके चकावहे चकामहे एवं खलु अग्रे उच्यते एत्वाभ्यासलोपौ मत्वा आह चेक इति मूले पश्यन्तु चेके नाम अत एकलमध्येनादेशादेर्लिटि एवं खलु कित्लिट् परतः अपेक्षितः अयञ्च आत्मनेपदेषु कित्लिट् परतः भवति सः कः त इति एवं खलु असंयोगात् लिट् कित् इत्यनेन तस्य कित्वं भवति अतः एत्वाभ्यासलोपौ अत्र प्रवर्तते परस्मैपदी चेत् तर्हि न प्रवर्तते तदा तु चकाक इति भवति स्म पपाच जगाम इतिवत् एवं खलु अतः अत्र एकवचने नाम प्रथमपुरुषस्य एकवचने अपि आत्मनेपदिषु एत्वाभ्यासलोपौ भवतः यदि अत एकहलमध्येनादेशादेर्लिटि इत्यस्य सूत्रस्य प्रकृते प्रवृत्तिः भवति तर्हि सम्यक् अतः तत्र
कथं रूपाणि इति चेत् चेके चेकाते चेकिरे मध्यमपुरुषे तत्र चेकिषे एवं खलु चेकिषे चेकाथे चेकिद्वे चेके चेकिवहे चेकिमहे एवं रीत्या अत्र रूपाणि अस्माभिः ज्ञेयानि एवं किल भवतु अग्रे पश्यामः अग्रे कः लकारः लृट् लकारः वर्तते तत्र कथं रूपाणि नैव लुट् वर्तते खलु अतः कथं रूपाणि धातुः वर्तते चक अतः चकिता चकितारो चकितारः चकितासे चकितासाथे चकिताध्वे चकिताहे चकितास्वहे चकितास्महे लृट् चकिष्यते चकिष्येते चकिष्यन्ते चकिष्यसे चकिष्येथे चकिष्यध्वे चकिष्ये चकिष्यावहे चकिष्यामहे प्रतिघातार्थोऽपि वर्तते अतः तत्र वस्तुतः उत्थापनार्थे अस्माकं भाषायां चक् इति प्रयुज्यते चक् अर्थात् उत्थापय इत्यर्थः परन्तु प्रतिघातार्थोऽपि भवति प्रतिघातार्थे प्रयोगः दृश्यते इति अहं स्मरामि तम तो उसको तो मैं चक दूंगा जी एवं अर्थात् तस्य कृते प्रतिघातमेव करिष्यामि एवं रीत्यापि लोके श्रूयते नाम तत्रत्य अस्मत्प्रान्ते एवं रीत्या वदन्ति केचन अस्तु भवतु नाम आम् अग्रे लुटः रूपाणि युक्तानि खलु लृटि कथं चकिष्यते चकिष्येते चकिष्यन्ते चकिष्यसे चकिष्येथे चकिष्यध्वे चकिष्ये चकिष्यावहे चकिष्यामहे लोटि चकतां चकेतां चकन्ताम् एवं खलु चकस्व चकेतां चकध्वं चकै चकावहि चकामहि एवं खलु अग्रे लङ् अचकता अचकेताम् अचकन्त अचकथाः अचकेताम् अचकध्वम् अचके अचकावहि अचकामहि ततः अग्रे वर्तते आम् किमस्ति अग्रे लिङ्लकारः खलु आम् चकेत चकेतां चकेरन् चकेथाः चकेथां चकेध्वं चकेय चकेवहि चकेमहि आशीलिङ्लकारः चकिशीष्ट चकिशीयास्तां चकिशीरन् चकिशीष्ठाः चकिशीयास्तां चकिशीध्वं चकिशीय चकिशीवहि चकिमहि लुङ्लकारः अचकिष्ट अचकिषाताम् अचकिषत अचकिष्ठाः अचकिषाथाम् अचकिड्ध्वम् अचकिषि अचकिष्वहि अचकिष्महि लृङ् अचकिष्यत अचकिष्येताम् अचकिष्यन्त अचकिष्यथाः अचकिष्येथाम् अचकिष्यध्वम् अचकिष्ये अचकिष्यावहि अचकिष्यामहि सम्यक् तदनन्तरं तत्र अग्रे भवति आम् अग्रिमः धातुः ग्राह्यः ककी इति व्याख्याता कथयति मूले ककिवकी श्वकित्रकी ढौकृ त्रौकृ श्वष्क वस्क मस्क टीकृ टीकृ तिकृ तीकृ रघिलघि गत्यर्थाः तर्हि पश्यन्तु ककी इत्यतः आरभ्य ककी इति कथितः धातुः ककी इति 94तमः धातुः ततश्च रघिलघि लघि लघि एवं खलु 800तमः धातुः एतावत्पर्यन्ताः एते धातवः कीदृशाः वर्तन्ते गत्यर्थाः वर्तन्ते इति भावः सम्यक् भवतु तर्हि व्याख्याता कथयति एते 15 धातवः आद्याश्चत्वारः इदितः प्रथमतया 4 वर्तन्ते खलु पश्यन्तु के ककि वकि श्वकि त्रकि ककि वकि श्वकि त्रकि एते इदितः अतः इदित्वान् नुं भविष्यति द्वितीयो वकारादिः नाम द्वितीयः 94तमः इत्यर्थः वकि तस्य आरम्भे वकारः वर्तते अतः अयं धातुः वकारादिः वर्तते इत्यर्थः अग्रे कथयति तृतीयस्तालव्यादिः श्वकि नाम श इति वर्णः तालव्यादिः तत्र वर्तते इति भावः पञ्चमषष्ठौ दशमाद्याः च पञ्चमषष्ठौ पञ्चमः षष्ठश्च कः
तत्र प्रथमः अस्ति ककि, द्वितीयः वकि, तृतीयः श्वकि, चतुर्थः त्रकि, पञ्चमः वर्तते ढौक्रि, षष्ठश्च वर्तते त्रौक्रि कथयति। पञ्चमषष्ठौ दशमाद्याश्चत्वारश्च रिदितः, एवं खलु। तर्हि सप्तमः श्वश्क, अष्टमः वस्क, नवमः लघि, नैव नवमः मस्क, दशमः टीकृ, एवम् एवम् एवं नाम पञ्चमषष्ठौ, नाम येषु पञ्चदशसु पञ्चमः कः, ढौक्रि, षष्ठः कः, त्रौक्रि, पुनः दशमाद्याः के, दशमः कः, टीकृ, ततः आरभ्य टिकृ, टीकृ, तिकृ, तीकृ, दशमाद्याः चत्वारः, कति ते, टिकृ, टीकृ, तिकृ, तीकृ इति, एते ये चत्वारः वर्तन्ते, एते च रुदितः वर्तन्ते, नाम ऋ इति येषां, ऋत् इति येषां ते रिदितः। सम्यक् अग्रे कथयति, दशमद्वादशौ इदुपुधौ, एवं खलु। दशमः कः आसीत्, टिकृ, टिकृ इति दशमः, एवं खलु। सः इदुपधः, नाम तत्र इकारः उपधायां दृश्यते। कथयति, रघिलघि इदुतौ चतुर्थान्तौ इति। रघिधातुः लघि च धातुः यः वर्तते, तस्य अन्ते घकारः, क ख ग घ नाम कवर्गस्य चतुर्थः वर्णः वर्तते। तदन्तौ एतौ नाम घकारान्तौ एतौ द्वौ धातौ स्तः इति भावः। कथयति, कङ्कत इत्यादौ इदित्वान् नुम्, मूले पश्यन्तु, कङ्कते इति एकं रूपं दत्तं, नाम एषु पञ्चदशसु धातुषु यः प्रथमः धातुः वर्तते तस्य एकं रूपं प्रदत्तम्, इदित्वान् नुम् भवति इति भावः। वदामः रूपाणि। कङ्कते, कङ्केते, कङ्कन्ते, कङ्कसे, कङ्केथे, कङ्कद्वे, कङ्के, कङ्कावहे, कङ्कामहे। लिटि च कङ्के, एवं खलु। कथं प्रक्रिया, कङ्क कङ्क ए, वा न वा, क कङ्क ए, कुहोश्चुः च कङ्क ए, चकङ्क ए, चकङ्के, एवं रीत्या। सम्यक्। तर्हि अग्रे चकङ्के, चकङ्काते, चकङ्किरे, चकङ्किषे, चकङ्काथे, चकङ्किध्वे, चचङ्के, चचङ्किवहे, चचङ्किमहे। सम्यक्। अत एव सर्वाणि रूपाणि वक्तव्यानि। अत्र प्रमादः अथवा जामिता त्यक्तव्या, यतोहि नूतनधातवः अग्रे भवन्ति, तेषां रुचिकराणि रूपाणि भवन्ति। अत्र वदिष्यामः चेदेव तत्र व्यवहारकालेपि कदाचित् स्मृतानि भवन्ति। अस्तु, नाम तानि रूपाणि। लुटि ककि धातुः खलु। आम्, कङ्किता, कङ्कितारो, कङ्कितारः, कङ्कितासे, कङ्कितासाथे, कङ्किताध्वे, कङ्किताहे, कङ्कितास्वहे, कङ्कितास्महे। तदनन्तरं कङ्किष्यते, कङ्किष्येते, नाम लिट् लकारे, कङ्किष्यते, कङ्किष्येते, कङ्किष्यन्ते, कङ्किष्यसे, कङ्किष्येथे, कङ्किष्यध्वे, कङ्किष्ये, कङ्किष्यावहे, कङ्किष्यामहे। सम्यक्। ततः अग्रे भवति लोट्, कङ्कतां, कङ्केतां, कङ्कन्तां, कङ्कस्व, कङ्केतां, कङ्कध्वं, कङ्कै, कङ्कावहै, कङ्कामहै। तदनन्तरं लङ्, अकङ्कत, अकङ्केताम्, अकङ्कन्त, अकङ्कथाः, अकङ्केताम्, अकङ्कध्वम्, अकङ्के, अकङ्कावहि, अकङ्कामहि। सम्यक्। तदनन्तरम् अग्रे भवति आम्, तत्र इदं जातं खलु। अग्रिमं भवति, कः लकारः अग्रे, अहं मध्ये मध्ये भ्रान्तः भवामि। लङ्लकारस्य उक्तानि खलु, लङ्लकारस्य वक्तव्यानि खलु। अकङ्कत, अकङ्केताम्, अकङ्कन्त, अकङ्कथाः, अकङ्केथाम्, अकङ्कध्वम्, अकङ्के, अकङ्कावहि, अकङ्कामहि। प्रायः उक्तानि आसन्, पुनः उक्तानि क्षन्तव्यः। विधिलिङ्लकारः, कङ्केत्, कङ्केतां, कङ्केरन्, कङ्केत्, कङ्केयातां, कङ्केरन्, कङ्केः, कङ्केथाः, कङ्केयाथां, कङ्केध्वम्। प्रथमपुरुषस्य एकवचने कङ्केत इति। अस्तु। उत्तमपुरुषे कङ्केय, कङ्केवहि, कङ्केमहि। आशीर्लिङ्गि कङ्किशीष्ट, कङ्किशीयास्तां, कङ्किशीरन्, कङ्किशीष्ठाः, कङ्किशीयास्थां, कङ्किशीध्वं, कङ्किशीय, कङ्किशीवहि, कङ्किशीमहि। सम्यक्। तदनन्तरं लुङ्लकारः, अकङ्किष्ट, अकङ्किषाताम्, अकङ्किध्वम्, अकङ्किषत, अकङ्किष्ठाः, अकङ्किषाथाम्, अकङ्किध्वम्, अकङ्किषि, अकङ्किष्वहि, अकङ्किष्महि। लृङि
अकङ्किष्यत अकङ्किष्येताम् अकङ्किष्यन्त अकङ्किष्यथाः अकङ्किष्येथाम् अकङ्किष्यध्वम् अकङ्किष्ये अकङ्किष्यावहि अकङ्किष्यामहि। व्याख्याता तु ढौकृधातोः विषये साक्षात् कथयन्नस्ति, परन्तु वयं ततः पूर्वं सर्वेषामपि धातूनां रूपाणि वदिष्यामः। अग्रे धातुः वर्तते वकि, चतुर्नवतितमः धातुः, पञ्चनवतितमः धातुः वकि। तत्र तदेव इदित्वान्नं भविष्यति। अतः वङ्कते वङ्केते वङ्कन्ते वङ्कसे वङ्के वङ्केथे वङ्कद्वे वङ्के वङ्कावहे वङ्कामहे। लिटि ववङ्के ववङ्काते ववङ्किरे ववङ्किषे ववङ्काथे ववङ्किद्वे ववङ्के ववङ्किवहे ववङ्किमहे। लुटि वङ्किता वङ्कितारो वङ्कितारः वङ्कितासे वङ्कितासाथे वङ्किताद्वे वङ्किताहे वङ्कितास्वहे वङ्कितास्महे। लृटि वङ्किष्यते वङ्किष्येते वङ्किष्यन्ते वङ्किष्यसे वङ्किष्येथे वङ्किष्यद्वे वङ्किष्ये वङ्किष्यावहे वङ्किष्यामहे। लोटि वङ्कतां वङ्क्यतां वङ्कन्तां वङ्कथा वङ्कस्व वङ्क्यथां वङ्कध्वं वङ्कै वङ्कावहै वङ्कामहै। लङि अवङ्कत अवङ्क्यताम् अवङ्कन्त अवङ्कथाः अवङ्क्यथाम् अवङ्कध्वम् अवङ्के अवङ्कावहि अवङ्कामहि। तदनन्तरं लङः अनन्तरं लिङ् एवं खलु। वङ्केत वङ्केयातां वङ्केरन् वङ्केथाः वङ्केयाथां वङ्केध्वं वङ्के वङ्केय वङ्केवहि वङ्केमहि। आशीर्लिङ्गि वङ्किशिष्ठ वङ्किषीयास्तां वङ्किषीरन् वङ्किशिष्ठः वङ्किषीयास्तां वङ्किषीध्वं वङ्किषीय वङ्किषीवहि वङ्किषीमहि। लुङि अवङ्किष्ट अवङ्किषाताम् अवङ्किषत अवङ्किष्ठाः अवङ्किषाथाम् अवङ्किढ्वम् अवङ्किषि अवङ्किष्वहि अवङ्किष्महि। तदनन्तरं तत्र अग्रे लृङ्लकारः अवङ्किष्यत अवङ्किष्येताम् अवङ्किष्यन्त अवङ्किष्यथाः अवङ्किष्येथाम् अवङ्किष्यध्वम् अवङ्किष्ये अवङ्किष्यावहि अवङ्किष्यामहि। सम्यक्। अग्रे धातुः वर्तते श्वकि। अत्रापि इदित्वान्नं भविष्यति। अतः श्वङ्कते श्वङ्काते श्वङ्किरे श्वङ्कते श्वङ्क्येते श्वङ्कन्ते श्वङ्कसे श्वङ्क्येथे श्वङ्कद्वे श्वङ्के श्वङ्कावहे श्वङ्कामहे। लिटि शश्वङ्के शश्वङ्काते शश्वङ्किरे शश्वङ्किषे शश्वङ्काथे शश्वङ्किद्वे शश्वङ्किषे शश्वङ्किवहे शश्वङ्किमहे। एवं खलु। लुटि श्वङ्किता श्वङ्कितारो श्वङ्कितारः श्वङ्कितासे श्वङ्कितासाथे श्वङ्किताद्वे श्वङ्कितास्वहे श्वङ्किताहे श्वङ्कितास्वहे श्वङ्कितास्महे। लृटि श्वङ्किष्यते श्वङ्किष्यते श्वङ्किष्येते श्वङ्किष्यन्ते श्वङ्किष्यसे श्वङ्किष्येथे श्वङ्किष्यद्वे श्वङ्किष्ये श्वङ्किष्यावहे श्वङ्किष्यामहे। लोटि श्वङ्कतां श्वङ्केतां श्वङ्कन्तां श्वङ्कस्व श्वङ्केथां श्वङ्कध्वं श्वङ्कै श्वङ्कावहै श्वङ्कामहै। सम्यक्। तदनन्तरं कः लकारः? लङ्लकारः अश्वङ्कत अश्वङ्केताम् अश्वङ्कन्त अश्वङ्कथाः अश्वङ्केथाम् अश्वङ्कध्वम् अश्वङ्के अश्वङ्कावहि अश्वङ्कामहि। तदनन्तरं लिङ्लकारः श्वङ्केत श्वङ्केयातां श्वङ्केरन् श्वङ्केथाः श्वङ्केयाथां श्वङ्केध्वं श्वङ्के श्वङ्कावहि श्वङ्कामहि। तदनन्तरम् आशीर्लिङ्लकारः श्वङ्किशिष्ठ श्वङ्किशीयास्तां श्वङ्किशीरन् श्वङ्किशीष्ठाः श्वङ्किशीयास्तां श्वङ्किशीढ्वं श्वङ्किशीय श्वङ्किशीवहि श्वङ्किशीमहि। ततः तत्र आशीर्लिङ्गः अनन्तरं लुङ् श्वङ्किष्ट नैव अडागमोऽपि अश्वङ्किष्ट अश्वङ्किषाता क्षन्तव्यः अश्वङ्किष्ट अश्वङ्किषाताम् अश्वङ्किषत अश्वङ्किष्ठाः अश्वङ्किषाथाम् अश्वङ्किढ्वम् अश्वङ्किषि अश्वङ्किष्वहि अश्वङ्किष्महि। लृङ्लकारे अश्वङ्किष्यत अश्वङ्किष्येताम् अश्वङ्किष्यध्वम् अश्वङ्किष्यन्त मध्यमपुरुषे अश्वङ्किष्यथाः अश्वङ्किष्येथाम् अश्वङ्किष्यध्वम् अश्वङ्किष्ये अश्वङ्किष्यावहि अश्वङ्किष्यामहि। सम्यक्। अद्यतनपाठे तावत् वयम् एषु पञ्चदशसु धातुषु श्वकि धात्वन्तमेव पठितवन्तः। इतः अग्रे तत्र अस्माभिः अग्रिमे पाठे पठिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुज्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे षड्षष्टितमः पाठः एषः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।